हरे कृष्ण। चतुर्दश अध्याय गुणत्रय विभाग योग। श्री भगवानुवाच परं भूयं प्रवक्ष्यामि ज्ञानं ज्ञानमुत्तमं यज्ञज्ञात्वा मुनयः सर्वे परं सिद्धिम् इतो गता। इदं ज्ञानम् उपाश्रित्य मम सार्धमम् आगता सर्गेऽपि न जायन्ते प्रलये न व्यथन्ति च। मम योनिर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहं सम्भव सर्वभूतानां ततो भवति भारत। सर्वजनिषु कौन्तेय मूर्तयः सम्भवन्ति या तस्यां ब्रह्म मदोजनिर अहं बीजप्रदो सत्यं रजस्तम इति गुणा प्रकृतिसम्भवा निबध्नन्ति महाबाहो देहे देहिनमव्ययम्। तत्र सत्यं निर्मलतत् प्रकाशकम् अनामयम् सुखसङ्गेन बध्नति ज्ञानसङ्गेन चानघ। रजोरागात्मकं विद्धि तृषासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनाम्। तमस अज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिस्निबध्नाति भारत। सत्यं सुखे सञ्जयति रजकर्माणि भारत। ज्ञानम् आवृत्तमं प्रमादे सञ्जयत्युत रजस्तमश्च विभूय सत्यं भवति भारत। रजं सत्यं तमश्चैव तमं सत्यं रजस्तथा सर्वदारेषु देहस्मिन् प्रकाशोपजायते। ज्ञानं यदा तदा विद्यत् विवृद्धं सत्यमित्युते। लोभप्रवृत्तिरारम्भ कर्मणामसमस्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ। अप्रकाश वृत्तिश्च प्रमोदमोहे एव च तमस्तानि जायन्ते विवृद्धि कुरु नन्दन। यदा सत्ये प्रवृत्ते तु प्रलयं जाति देहोभृत तदत्तमविदं लोकम् अमूलं प्रतिपदत्ते। रजसि प्रलयं गत्वा कर्मसङ्गेषु जायते तथा प्रलीनस्य तमसि मूढयोनिषु जायते। कर्मणां सुकृतिसाहो सात्विकं निर्मलं फलम् रजसस्तफलं दुःखम् अज्ञानं तमसो फलम्। सत्यं सञ्जायते ज्ञानं रजसलोभ एव च प्रमदमोहो तमसं भवतज्ञानमेव च। ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसा जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसा। नानां गुणेभ्यः कर्तारं यदा दृष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं स अधिगच्छति। गुणानेतानतीत्यत्रिन् देहि देहसमुद्भवान् जन्ममृत्युजरा दुःखैर्विमुक्तमृतमश्नुते। अर्जुन उवाच कैलाङ्गस्त्रीणि गुणानेतानतीत भवति प्रभो किमाचार्य कथं चैतं स्त्रीणां गुणानतिवर्तते। श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न देष्टिशं प्रवृत्तानि तानि काङ्क्षति। उदासीनवदासीन गुणैर्जनविचलते गुणा वर्तन्ते इत्यव्यं य अवतिष्ठति निङ्गते। समदुःखसुखस्थ समलोष्टाश्चन तुल्यप्रियप्रियधीरस्य तुल्यनिन्दात्मसंस्तुति। मानोपमानस्य तुल्यस्य तुल्यमित्रादिपक्षया सर्वारम्भपरित्यागी गुणातीतः स उच्यते। मां च व्यभिचारेण अभक्तियोगेन सेवते सगुणान् समितितान् ब्रह्मभूयाय कल्पते। ब्रह्मण हि प्रतिष्ठाहम् अमृतस्य वायस्य च
শাশ্বতস্য চ ধর্মস্য সুখস্য কান্তিকস্য চ। ইতি শ্রীমদ্ভগবদ্গীতার গুণত্রয় বিভাগযোগ নামক চতুর্দশ অধ্যায় শ্লোক সমাপন। হরে কৃষ্ণ।